श्रीकान्ताय कल्याणनिधय निधय हरति नाम श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् लक्ष्मीसविभ्रमलोकसत्यं विभ्रं चक्षुषे सर्वलोकानां वेङ्कटेशाय मङ्गलम् श्रीवेङ्कटाद्रिशृङ्गाय मङ्गलाभरणाङ्ग्रगये मङ्गलानामनिवासाय वेङ्कटेशाय मङ्गलम् सर्वावय सौन्दर्यसम्पदा सर्वचेतसां सदा सम्मोहनायस्तौ वेङ्कटेशाय मङ्गलम् नित्याय निर्वध्याय सत्यानन्दितात्मने सर्वान्तरात्मने श्रीमद्वेङ्कटेशाय मङ्गलम् स्वतः सर्वविधै सर्वशक्तये सर्वशेषिणे सुलभाय सुशीलाय वेङ्कटेशाय मङ्गलम् परस्मै ब्रह्मणे पूर्णकामाय परमात्मने प्रपन्नपरतत्त्वाय वेङ्कटेशाय मङ्गलम् अकालतत्त्वविशान्ताय आत्मानमनुपश्यताम् अतृप्तामृतरूपाय वेङ्कटेशाय मङ्गलम् प्रायः स्वचरणौ पुंसां शरण्यत्वेन पाणिना कृपया दर्शयते श्रीमद्वेङ्कटेशाय मङ्गलम् श्रीकान्ताय कल्याणनिधय निधय हरति नाम श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् लक्ष्मीसविभ्रमलोकसत्यं विभ्रं चक्षुषे सर्वलोकानां वेङ्कटेशाय मङ्गलम् श्रीवेङ्कटाद्रिशृङ्गाय मङ्गलाभरणाङ्ग्रगये मङ्गलानामनिवासाय वेङ्कटेशाय मङ्गलम् सर्वावय सौन्दर्यसम्पदा सर्वचेतसां सदा सम्मोहनायस्तौ वेङ्कटेशाय मङ्गलम् नित्याय निर्वध्याय सत्यानन्दितात्मने सर्वान्तरात्मने श्रीमद्वेङ्कटेशाय मङ्गलम् स्वतः सर्वविधै सर्वशक्तये सर्वशेषिणे सुलभाय सुशीलाय वेङ्कटेशाय मङ्गलम् परस्मै ब्रह्मणे पूर्णकामाय परमात्मने प्रपन्नपरतत्त्वाय वेङ्कटेशाय मङ्गलम् अकालतत्त्वविशान्ताय आत्मानमनुपश्यताम् अतृप्तामृतरूपाय वेङ्कटेशाय मङ्गलम् प्रायः स्वचरणौ पुंसां शरण्यत्वेन पाणिना कृपया दर्शयते श्रीमद्वेङ्कटेशाय मङ्गलम् श्रीकान्ताय कल्याणनिधय निधय हरति नाम श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् लक्ष्मीसविभ्रमलोकसत्यं विभ्रं चक्षुषे सर्वलोकानां वेङ्कटेशाय मङ्गलम् श्रीवेङ्कटाद्रिशृङ्गाय मङ्गलाभरणाङ्ग्रगये मङ्गलानामनिवासाय वेङ्कटेशाय मङ्गलम् सर्वावय सौन्दर्यसम्पदा सर्वचेतसां सदा सम्मोहनायस्तौ वेङ्कटेशाय मङ्गलम् नित्याय निर्वध्याय
सत्यानन्दितात्मने सर्वान्तरात्मने श्रीमद्वेङ्कटेशाय मङ्गलम्। स्वतः सर्वविधै सर्वशक्तये सर्वशेषिणे सुलभाय सुशीलाय वेङ्कटेशाय मङ्गलम्। परस्मै ब्रह्मणे पूर्णकामाय परमात्मने प्रपन्नपरतत्त्वाय वेङ्कटेशाय मङ्गलम्। अकालतत्त्वविशान्ताय आत्मानमनुपश्यताम् अतृप्तामृतरूपाय वेङ्कटेशाय मङ्गलम्। प्रायः स्वचरणौ पुंसां शरण्यत्वेन पाणिना कृपया दर्शयते श्रीमद्वेङ्कटेशाय मङ्गलम्। श्रीकान्ताय कल्याणनिधय हरति नाम श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। लक्ष्मीसविभ्रमलोकसत्यं विभ्रं चक्षुषे सर्वलोकानां वेङ्कटेशाय मङ्गलम्। श्रीवेङ्कटाद्रिशृङ्गाय मङ्गलाभरणाङ्गये मङ्गलानामनिवासाय वेङ्कटेशाय मङ्गलम्। सर्वावय सौन्दर्यसम्पदा सर्वचेतसां सदा सम्मोहनायस्तौ वेङ्कटेशाय मङ्गलम्। नित्याय निर्वध्याय सत्यानन्दितात्मने सर्वान्तरात्मने श्रीमद्वेङ्कटेशाय मङ्गलम्। स्वतः सर्वविधै सर्वशक्तये सर्वशेषिणे सुलभाय सुशीलाय वेङ्कटेशाय मङ्गलम्। परस्मै ब्रह्मणे पूर्णकामाय परमात्मने प्रपन्नपरतत्त्वाय वेङ्कटेशाय मङ्गलम्। अकालतत्त्वविशान्ताय आत्मानमनुपश्यताम् अतृप्तामृतरूपाय वेङ्कटेशाय मङ्गलम्। प्रायः स्वचरणौ पुंसां शरण्यत्वेन पाणिना कृपया दर्शयते श्रीमद्वेङ्कटेशाय मङ्गलम्। श्रीकान्ताय कल्याणनिधय हरति नाम श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। लक्ष्मीसविभ्रमलोकसत्यं विभ्रं चक्षुषे सर्वलोकानां वेङ्कटेशाय मङ्गलम्। श्रीवेङ्कटाद्रिशृङ्गाय मङ्गलाभरणाङ्गये मङ्गलानामनिवासाय वेङ्कटेशाय मङ्गलम्। सर्वावय सौन्दर्यसम्पदा सर्वचेतसां सदा सम्मोहनायस्तौ वेङ्कटेशाय मङ्गलम्। नित्याय निर्वध्याय सत्यानन्दितात्मने सर्वान्तरात्मने श्रीमद्वेङ्कटेशाय मङ्गलम्। स्वतः सर्वविधै सर्वशक्तये सर्वशेषिणे सुलभाय सुशीलाय वेङ्कटेशाय मङ्गलम्। परस्मै ब्रह्मणे पूर्णकामाय परमात्मने प्रपन्नपरतत्त्वाय वेङ्कटेशाय मङ्गलम्। अकालतत्त्वविशान्ताय आत्मानमनुपश्यताम् अतृप्तामृतरूपाय
वेङ्कटेशाय मङ्गलम् प्रायः स्वचरणौ पुंसां शरण्यत्वेन पाणिना कृपया दर्शयते श्रीमद्वेङ्कटेशाय मङ्गलम्।